प्रार्थनाश्लोकं वदतु। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। धन्यवादः। सर्वे कुशलिनः इति मन्ये। अस्तु, अद्य वयं एकं चलचित्रस्य भागं दृष्ट्वा कक्षाम् आरभामहे। सजीव महोदय, अहं यूट्यूब इत्यस्मात् एकं चलनचित्रं दर्शयामि, परन्तु कॉपीराइट इति विषये क्लेशः भवति वा इति चेत् इदानीं रेकॉर्डिंग किं करोमि? कॉपीराइट विषये केचन क्लेशः भवेत्। अस्तु, तर्हि वयं किं कुर्मः? अहं तत्र जालपुटं गच्छामि, तत्र गत्वा so we can note the video, ततः परं रेकॉर्डिंग स्टॉप कुर्वन्तु, करोतु कृपया। ये ततः परं वीडियो द्रष्टुम् इच्छन्ति ते द्रष्टुं शक्नुवन्ति। सम्यक् आलोचना। Put the link in the description. I guess that will be helpful. For that video, we put the link in the description. अस्तु, एकनिमिषम्, अहं स्क्रीन् शेर् करोमि। स्क्रीन् शेर् कुत्र अस्ति? अपि लिंक अपि कृपया प्रेषयतु तत्र चैट मध्ये। अहं तत् लिंक यूट्यूब मध्ये पोस्ट करोमि। अस्तु महोदय, धन्यवादः। इदानीं स्क्रीन् दृश्यते किल? दृश्यते। अस्तु, इदानीं रेकॉर्डिंग मुद्रणं पास् करोमि। स्थगयति वा? अस्तु, अस्तु। किमर्थम् एतत् चित्रम् इत्युक्ते तस्मिन् आचार्याणां विधिलिङ् लकारस्य कर्मणि च कर्तरि रूपयोः बहु उपयोगः आसीत्। भवन्तः तत् दृष्टवन्तः वा? आमां, सर्वे आत्मनेपथिनः अस्ति। आत्मनेपथि रूपाणि कर्मणि आत्मनेपथि रूपाणि। आम् आम्, तत्र यदि वयं कामक्रोधान् अस्माभिः कामक्रोधान् न त्यजेत् तर्हि सुखं न लभ्येत इति सर्वं ते वदन्ति। अस्तु, विध्यर्थे विधिलिङ् लकारस्य प्रयोगः तस्मिन् चित्रे। अस्तु, तस्मिन्नपि चलचित्रे जगद्गुरुस् आफ् शृङ्गेरी इति चित्रस्य नाम अस्ति। पूर्णं चित्रं यूट्यूब मध्ये अस्ति। तत्र बहुषु स्थलेषु आचार्याणां व्याख्यानम् आगच्छति। अतः भवन्तः द्रष्टुम् इच्छन्ति चेत् कृपया पश्यन्तु। परन्तु आचार्याणां क्रियापद उपयोगः वयं अस्माभिः अवधेयं भवेत्। यतः ते कुत्रापि इक्तवतु इति सर्वं प्रत्ययानां उपयोगं न कुर्वन्ति। So never does he say कृतवान् or something. He will use
very appropriate lakaras, including even lung lakara, lit lakara. So in the beginning, he will say Shankaracharyaha avatatara iti. That is a use of lit lakara with the prefix. I mean, I have not seen anyone use such a pure language except Acharya. अतः कृपया पश्यन्तु यदा समयः जातः अस्ति. नाम किम् Jagadgurus of Sringeri iti nama. Bharati Tirtha Swamikal. Bharati Tirtha. YouTube title. The YouTube Bharati Tirtha. No, YouTube video title. Sharda Mahodaya. YouTube video title. YouTube. Chat मध्ये अस्ति लिंक तदपि उपयोक्तुं शक्नुमः. अस्तु, अद्य वयं पुनरवलोकनमेव कुर्मः. अत्र परिचयः इति पुस्तकम् अस्ति किल. मच्छिकायाः पुस्तकम् एव किं महोदय? मच्छिकायाः पुस्तकम् एव न संस्कृतभारती. संस्कृतभारती. तेषाम् अत्र पत्रालयद्वारा अथवा डिस्टेन्स् एजुकेशन् तस्मिन् परिचयः इति द्वितीयं पुस्तकम् अस्ति, द्वितीयं स्तरं. परिचयः इति परीक्षामेव जयकुमार महोदयः माम् अस्मान् प्रेरयति तदेव लेखितुम् अस्मान् प्रेरयति किल. परिचयः इति पुस्तकम् अहम् अपश्यम्. गुड् न्यूस् इस् एतावत् पर्यन्तं यत् अस्माभिः पठितं तत् पर्याप्तं. नूतनम् अंशं किमपि नास्ति. There is nothing more needed to learn. All the topics we have covered, that is sufficient for Parichaya exam. But they will be asking for stories and their questions and all. They may be prashnaha. तत्र गच्छामः. आमां तत्र गच्छामः. परन्तु पूर्वस्यां कक्षायां विसर्गसन्धिः इति अस्ति इति सर्वं चर्चाम् आसीत्. परन्तु विसर्गसन्धिः परिचयः इति पुस्तके नास्ति. अतः तत् सिलेबस् मध्ये नास्ति. So we have covered everything required for the exam. इदानीं पुनरवलोकनमेव तावदेव. अत्र एकम् अंशम् अस्ति यत् वयं कक्षायां तावन्तं न कृतवन्तः. सः अंशः अस्ति अनुवादपद्धतिः. अनुवादपद्धतिः इत्युक्ते ट्रान्स्लेशन्. कथम् आङ्ग्लभाषायाः संस्कृतेन अनुवादं करणीयम्, अपि च विपरीत दिश्यामपि. अतः अद्य कांश्चन तादृशान् अभ्यासान् वयं कुर्मः. अहं कांश्चन अभ्यासान् चित्तवान्. इदानीं स्क्रीन् शेर् करोमि. अस्तु, दृश्यते वा? अस्तु, इदानीं वयं एतत् आरभामहे. प्रथमम् अस्ति एतत्. अत्र पश्यन्तु, पञ्चवाक्यानि सन्ति. अत्र सर्वत्र ऐ ऐ ऐ मी ऐ इति सन्ति. परन्तु संस्कृते कथम् एतत् सर्वं वक्तव्यम् इति पश्यामः. प्रायः वयं सर्वे जानीमः, परन्तु तथापि अभ्यासार्थे कुर्मः. अस्तु, अद्य क्रमः भाग्या महोदय भवती एव प्रथमा इति चिन्तयामि. कृपया अस्तु,
पञ्चवाक्यानाम् अनुवादं करोतु. Okay. I don't know. Aham na janami. I want. Aham ichhami. I have a headache. Mama शिरोभारम् अस्ति अथवा शिरोवेदना. शिरोवेदनम् अस्ति. Okay. He told me saha mam saha mam vadati. He told me avadat. अस्तु. Mam avadat. I'm intelligent. Aham निपुणः सम्यक् सम्यक्. अथवा अहं बुद्धिमती. अस्तु. अत्र एकम् अवधेयम् अस्ति. ऐ वाण्ट् इति अहम् इच्छामि इत्युक्ते ऐ वाण्ट् इति अस्ति, परन्तु मोर् लैक् ऐ विश्. अत्र आवश्यकम् इति शब्दः अस्ति किल. आवश्यकम् इति शब्दम् उपयुज्य कथं वदामः ऐ वाण्ट्. अहम् आवश्यकम् इति माम् आवश्यकं नास्ति. मह्यम् आवश्यकं. For me, right? मह्यम् आवश्यकं. सम्यक्. तथापि I am intelligent, अहं बुद्धिमान्, अहं बुद्धिमती इति सम्यक्. परन्तु अन्यां विभक्त्याम् उपयुज्य वाक्य अनुवादं कर्तुं शक्नुमः वा? अन्य कान् उपयुज्य विभक्तिं. Which one? I am intelligent. आम्. निपुणः. No, vibhakti. विभक्ति प्रयोगः. शब्दः तु उचितः. So you want us to translate that I am into the different. I am intelligent is in the different vibhakti. Not Tritiya. मह्यं बुद्धि. मयि बुद्धि अस्ति. आम् सम्यक्. Okay, मयि बुद्धिः अस्ति. उत्तमं महोदय, उत्तमम्. तथा अत्र आङ्ग्लभाषायाम् ऐ एव अस्ति. तथापि संस्कृते मयि बुद्धि अस्ति. Is that the correct way to say it? मयि बुद्धि अस्ति. न, द्वयमपि सम्यक् एव. अहं बुद्धिमती सम्यक्. अहं बुद्धिमान् बुद्धिमती सम्यक्. मह्यं बुद्धिः अस्ति तदपि सम्यक् एव. क्षम्यतां. मयि विभक्ति सप्तमी. So buddhi is in me. बुद्धि is in प्रथमा. Is in me. बुद्धि is in me. अस्तु. एषः एकः अंशः. इतोपि अभ्यासान् पश्यामः. एतत् अस्तु. अत्र अस्तु. इतोपि अभ्यासान् किमर्थम् एतानि इति अग्रे पश्यामः. परन्तु भानुमहोदय, भवान् अस्ति वा? अस्मि महोदय. भानुमहोदय, कृपया एतेषाम् अनुवादं करोतु. I did not know this matter at all. अहम् अस्मिन् विषयं
न ज्ञातवान् अस्तु परन्तु at all किमपि अस्मिन् विषये किमपि न ज्ञातवान् किञ्चित् अपि अस्तु अहम् अस्मिन् विषये किमपि न ज्ञातवान् अस्तु सम्यक् सम्यक् अहम् एतं विषयम् एव न ज्ञातवान् एतं विषयं किञ्चित् अपि न आम् एतं विषयं तदपि वक्तुं शक्नुमः द्वितीया विभक्तौ एतं विषयम् अहम् विषयम् एव न ज्ञातवान् आम् न ज्ञातवान् एव न ज्ञातवान् एव एव न ज्ञातवान् इत्युक्ते I did not only know this matter ओके न ज्ञातवान् एव न ज्ञातवान् एव उत्तमम् So is it aham etam vishayam na jnatavan eva? आम् अस्तु भानुमहोदय कृपया अग्रिमम् He goes to the office by bus. सः कार्यालयं लोकयाने गच्छति लोकयाने वा लोकयानेन आम् आम् तृतीया उत्तमं लोकयानेन गच्छति अस्तु अग्रिमं करोतु कृपया I bought 3 pens for 10 rupees. अहं त्रयः लेखनीः दश रूप्यकैः क्रीतवान् उत्तमम् उत्तमं कति It would be Tisra, right? If it's Lekhani. आम् आम् तदेव तदेव तिस्रः तिस्रः इत्यस्य द्वितीया विभक्ति द्वितीया तदपि तिस्रः एव चिन्तयामि Can you tell the sentence again? I got कृपया भानुमहोदय वदतु अहं तिस्रः लेखनीं दश रूप्यकैः क्रीतवान् आम् 10 रूप्यकैः ओके आम् 10 रूप्यकैः although literal translation for 10 rupees iti angla bhashayam vadamah tatapi संस्कृते 10 रूप्यकैः तृतीया विभक्ति आम् यदा क्रीणार्थं रूप्यकस्य विषयं वदामि चेत् तृतीया एव सम्यक् अस्ति इति अहं चिन्तयामि सम्यक् अस्तु इतोपि एकं करोतु कृपया Talking in Sanskrit is very easy. संस्कृते वदनं अति सुलभं सम्भाषणं सम्भाषणं सुलभम् उत्तमम् अतिसुलभं खलु अतिसुलभम् आम् अतिसुलभम् एकवारं कृपया पुनः वदतु महोदय एकवारं संस्कृते सम्भाषणं कर्तुम् अतिसुलभं कर्तुम् ओके बहु सरलमेव संस्कृते सम्भाषणं सुलभं तावदेव कर्तुम् अत्र न आवश्यकं सम्भाषणम् अतिसुलभं राइट अतिसुलभम् अत्र संस्कृते सम्यक् एव अस्मिन् सन्दर्भे अन्या विभक्तिः उचिता अस्ति वा अथवा युक्ता अस्ति वा संस्कृतेन
संस्कृतेन संस्कृतेन सम्भाषणम् अतिसुलभं तदपि सम्यक् in Samskrita Bharati they normally tend to use Tritiya Vibhakti whenever they are saying translate into Sanskritam. Sanskritena anudyata athava anuvadantu. It is Saptami Vibhakti api samyak eva, but somehow in Samskrita Bharati they seem to use Tritiya, at least in the book. Ataha tadapi avadeyam. Astu अग्रे कः भवेत् मोहिनी महोदया इति चिन्तयामि कृपया करोतु You did not tell me this yesterday. Bhavan, what is the word? Shwaha is tomorrow. I forgot. Yeah. Yeah. Bhavan yah mama na vadi na did not tell me. Na avadat. Aham yah mama na avadat. No, you. Yeah. Bhavan I said. Bhavan is Bhavan. Mama. Mama or mom? Mom. Bhavan mom yah na avadat. This would this would be it could be any linga, pullinga, strilinga, or then it would be etat, or it could be eshaha or esha. एतत् यत्र विशेष्य पदं नास्ति तत्र सर्वदा नपुंसकलिङ्गे एव रूपम् अतः भवान् यः मां न एतत् न अवदत् उत्तमम् एतत् और एतं द्वितीय और प्रथम द्वितीय एव परन्तु नपुंसकलिङ्गरूपम् right? Tell is किं भवती किम् उक्तवती? Can't hear. Tavan or something like that. भाग्य भवती किम् उक्तवती? हयोर्ध महोदय कृपया वदतु एतत् भवान् मया ह्यः न उक्तं माम् इति मया न इत्युक्ते वित् मी न उक्तम् असम्यक् उक्तम् इति कर्मणि प्रयोगः अतः उक्तवान् इति सम्यक् उक्तवान् Can we use kathayat na akathayat? Mahyam na akathayat? Mahyam na akathayat. Tat bahu uttamam. Uttamaha prayogaha. So there is a concept of direct and indirect object. Vayam janimaha dhatavaha tridaha bhavanti. 3 types of dhatus. अकर्मक धातुः वयं जानीमः अकर्मकाः धातवः तथैव सकर्मक धातवः तान् अपि वयं जानीमः इदानीं पश्यामः अकर्मक कुत्र एकनिमिषम् अस्ति अकर्मक वयं जानीमः किल मोहिनी महोदय कृपया अकर्मक धातोः एकम् उदाहरणं ददातु हसति अकर्मक कर्म नास्ति
अहम् हसामि अहं किं हसामि इत्यस्य अनर्थः भवेत् सकर्मकः पठामि पठामि अत्र कर्म अस्ति अहं किं पठामि इति इत्यस्मिन् प्रश्ने अर्थः अस्ति अहं पुस्तकं पठामि अथवा अहं ग्रन्थं पठामि अन्यत् अन्या अपि विधा अस्ति का कोऽपि जानाति वा द्विकर्मः उत्तमम् उत्तमं द्विकर्मक द्विकर्मक इदानीम् उदाहरणं ददामि क्लासिक् एग्जाम्पल् अस्ति ददाति ददाति इत्यस्मिन् there is a direct object, there is an indirect object. इदानीम् आङ्ग्लभाषायामेव वदामि I give the book to him. अत्र the book इति एकं कर्म अस्ति him इति अन्यत् कर्म अस्ति अवगच्छन्ति So you can say I give with if book is the karma pada, right? आम् अत्र प्रायः अस्तु मोहिनी महोदय भवती एव एतस्य अनुवादं वदतु I give the book to him. Aham tvam pustakam dadami. अस्तु Tvam is you, right? No, tvam is you. एकनिमिषम् अहं Him, sorry. Him. किं त्वां चिन्ता नास्ति त्वाम् I give the book to you okay भवतु अहं त्वां पुस्तकं ददामि अत्र पश्यन्तु अहं तं पुस्तकं ददामि अहं तं किम् इत्युक्ते तम् आम् सम्यक् सम्यक् अस्तु इदानीं पश्यन्तु अत्र कर्मद्वयम् अस्ति there is त्वां पुस्तकं कर्मद्वयम् अस्ति however एतत् वाक्यं सम्यक् एव साधु एव एतत् वाक्यं साधु तथापि प्रायः वयं कथम् एतत् लिखामः अहं पुस्तकं त्वां ददामि तस्मै पुस्तकम् आम् अहं तुभ्यं पुस्तकं ददामि अथवा अहं तस्मै हिम् इत्युक्ते तस्मै चतुर्थी विभक्ति इत्यस्याः उपयोगं कृत्वा प्रायः वयम् एतादृशवाक्यं निर्मामः अत्र किम् अवधेयम् इत्युक्ते यूजुअली द्विकर्मकधातूनां कर्मद्वयम् अस्ति द डायरेक्ट ऑब्जेक्ट इत्युक्ते द बुक इति डायरेक्ट ऑब्जेक्ट now अत्र the thing to note is वाक्यद्वयम् अपि सम्यक् साधु they are both correct but usually the direct object is in dvitiya the indirect object is in chaturthi okay indirect object ityukte you अस्मिन् सन्दर्भे तथा एव I talk तस् किम् आसीत् वाक्ये किम् आसीत् you did not tell this to me astu I tell this to you atra this iti direct object you iti indirect object तथापि इतोपि सामान्यतया किं कुर्मः इत्युक्ते usually only for da dhatu and a few other limited dhatus like
अहं तस्मै एतत् प्रेषयामि. तस्मिन् सन्दर्भे चतुर्थी विभक्तिम् उपयुञ्ज्महे. अन्येषु स्थलेषु द्वयोः अपि द्वितीया विभक्ति एव अस्ति. So I tell this to you, aham tvam etat vadami iti samyak, अथवा aham tubhyam etat vadami ityapi samyak. But normally we will use vikarmaka form for most of the vikarmaka dhatus, except for dadati, preshayati iti sarvam. So in the reason I'm telling this is in the exam, unless you see dadati or a few other verbs, you can write both the direct and indirect object in Ditya Vibhakti. So Bhagya Mahodaya, something like what are the verbs that would be in Chaturthi Vibhakti? Is it like dadati and what else? Preshyati and what else? Kathayati is one of them, right? Kathayati, I think, is one of them. Pruchati. Pruchati is also. Pruchati is Vikarmaka. Kupyati. Kupyate? Something. Kupyati is Sakarmaka. Oh, I It see. is not. No. Is it? Anchor is There is some. कृपया वदतु. पृच्छति अपि अस्ति विकर्मकः. पृच्छति विकर्मकः. So Can you tell the list, Haivat Mahodaya? I'm getting confused. no, अहमपि न जानामि. Everybody's correct, but I just want it in order. No. अहमपि न जानामि. There is no such official list as such because both these forms are correct. अहं त्वां पुस्तकं ददामि इत्यपि सम्यक्, अहं तुभ्यं पुस्तकं ददामि इत्यपि सम्यक्. But in Sanskrita Bharati texts, usually for dadati, preshayati, apicha prichati, Yachati also, I think. So these are अर्थः कः? Dvitiya Vibhakti. Both the karmas get Dvitiya Vibhakti. Both karmas can get Dvitiya Vibhakti, or one can be in Dvitiya, another can be in Chaturthi. And I mean, both of these are correct. Oh. So especially for these words, this may fall in Dvitiya Vibhakti in sentence. In Chaturthi Vibhakti. Chaturthi. But I mean, Chaturthi both are correct. Both are correct. It's just that the convention followed in the book. Tavadeva aham vadami. Oh. Oh, yeah. Chitrapur Mutt has that the list Yeah, of it has a list. Remember, that's what I was thinking. I think Yeah. Rochki also is there in that list. So is it that list I'm talking about, but it's not necessary that is what Haivat Mahodaya is saying. But in that list, they also talk about Kruddadi and all those things. Yeah, But, something like that. Yeah. न तत् भिन्न प्रयोगः. इदानीं किमस्ति? see, for example, Ramaha, Ravanaya, so it's like Chaturthi will come, right? Like for example, Asuyati, Krudyadi, Kupyadi. Yeah, emotions, anything to do with emotions. That's Chaturthi we use. Is it not? That's different. परन्तु न तत् भिन्नः. किमर्थम् इत्युक्ते सजीव महोदय भवान् एव वदतु कृद् अथवा कुप् इति धातुः अकर्मकः वा सकर्मकः वा द्विकर्मकः वा? Akarmakah. अकर्मकः. उत्तमम्. अकर्मक धातुः सः. अतः चतुर्थी विभक्त्याम् अस्ति इति वदन्ति. I mean, you can also think of the person you are getting angry with as the indirect object, I guess. Okay. So, but tatapi, I mean, you will just stick to akarmaka.
That is the standard accepted practice. I think Mohini and Bhagya, I think what we are talking about from Chitraput, I think it's a different context, I think, right? I don't know. Looks like this is different, I think. Vikarmakaha, I don't know. Vikarmaka Dhatu, I don't think is explicitly explained in the Parichaya book, but it is there in other courses, like Gita Sopanam 2, it is there. Okay. Whatever we were saying, so we did some exercises where we said, for example, Asuyati, Kupyati, Yachati, all these Katayati, all these things we should go in Chaturthi. Some kind of a rule they said, yeah. The object too. Tad Binnam. That is a different thing. Astu, etat avagatam kila. Vastutaha, there are, although you may rarely see this used, there is another part to this Vikarmaka. So, if you want to say something like, I take the book from him. I take the book from you. Katam vadamaha Mohini Mahodaya bhavati eva vadatu. Aham pustakam. It would be from. Astu tvattiti asti, but you can also use bhavan or bhavati. Kimapi. Okay. Aham then would be from you would be Chaturthi Vibhakti, right? So No. From you. Panchami. Aham pustakam take is what would you say for take? Svikaroti. Svikaromi. I'm not getting the word. From you would be Bhavatah. Bhavatah, right? Bhavatah, yeah, Panchami would be Bhavatah. Bhavatyaha. Bhavatya would be Strilinga. Samyak. Bhavatyaha pustakam swikaromi. Swikaromi. Uttamam. Now, actually, even in this case, it is possible to just use Ditiya Vibhakti for both the references. So you can use, I take the book from you, Bhavantam pustakam swikaromi. Tadapi samyak. Parantu tatra idanim na gacchamaha. I'm just telling it, and that is it. Bhavantam also is correct. Astu. Agre gacchamaha. Ataha mahyam na kathayati, mahyam na kathayat tadapi samyak, mam na kathayat tadapi samyak. Astu. Kripaya Mohini Mahodaya. Hayavart Mahodaya, ekah prashna अस्ति. Kripaya vadatu. Yatra I अस्ति, aham upayujyam avashyakam va? इत्युक्ते कर्मपदे करोमि ददामि इति आगच्छति, अहं किम् आवश्यकम्? Avashakam nasti. Nasti. Since it has I, we start with that usually, I think, because it's there. It's easy for us to. आम् जानामि परीक्षाविषये एव पृच्छामि. परीक्षायाम् अहं लेखनीयं वा? आम् अहम् इति लिखन्तु, यतः कुत्रापि सर्वत्र उत्तरेषु अहम् इति अस्ति एव, तथा एव अहं दृष्टवान्, अतः कृपया तदपि योजयतु. अस्तु, धन्यवादः. हैवत् महोदय, एकः प्रश्नः अस्ति. कृपया. णित् सर्वे धातवानां णित् प्रयोगे अपि द्विकर्मकः भवति. कारयति, गापयति, कथयति. ओ एवं वा, एवम्. अस्तु. तत्र सर्वत्र द्विकर्मकः एव भवति.
ओ उत्तमं महोदय महोदय Say that again. उत्तमम् उत्तमं कृपया पुनः वदतु धातवानां निट् प्रयोगः यथा करोति कारयति गायति गापयति जानाति ज्ञापयति Yeah, okay. Causative, causative, is it causative? तत्र सर्वत्र द्विकर्मकः एव भवति अहं बालिकां कथां कथयामि अहं बालिकां गीतं गापयामि so I get the song sung from the तत्र अस्ति वा इति अहं पृच्छामि महोदय ओ भवान् पृच्छति वा प्रायशः अस्ति इति अहं मन्ये अहं पृच्छामि अस्ति इत्येव अहमपि चिन्तयामि परन्तु एतस्मिन् विषये अहं न चिन्तितवान् प्रायशः सर्वत्र द्विकर्मक एव भवति तत्र अस्तु महोदय अहमपि दृष्ट्वा वदामि धन्यवादः बहु उत्तमम् अंशम् अस्तु मोहिनी महोदय कृपया अग्रे Traveling by bus is inexpensive. Lokayane prayanam inexpensive. Lokayane prayanam inexpensive. How would you say? Inexpensive कथं वदामः कोऽपि जानाति वा अहमपि न जानामि अल्पार्घम मार्गम is expensive अल्पार्घः is inexpensive अल्पार्घः लोकयाने प्रयाणम् अल्पार्घम् अस्ति अल्पार्घः अस्ति अल्पार्घम् अस्ति महार्घः अल्पार्घः द्वयोः विपरीत अर्थः शब्दः So is it correct or किञ्चित् चिन्तयतु अत्र ट्रावेलिंग बाय बस इति अस्ति लोकयानेन प्रयाणम् again I forgot the word अल्पार्घः प्रयाणम् अल्पार्घम् Matrana ga or is it Alpargham. Which ga is it? Alpargham. Not Argha. क्षम्यतां घ अस्ति तत्र महार्घ अल्पार्घ अस्तु धन्यवादः मोहिनी महोदय अंतिमम् अपि वाक्यं करोतु I have written the story in Sanskrit. In Sanskrite. So aham Sanskrite katha alikham. उत्तमम् तथापि कथां कथां alikham. अस्तु अहं संस्कृतेन कथाम् अलिखम् इति because in Sanskrit it says right न तदेव अहं वदामि परीक्षायाः विषये सो अस्तु अहम् इदानीं दृष्ट्वा वदामि वयम् अग्रे गच्छामः अस्तु अग्रे कः I have a question here were you telling another way to write it like Sanskritena आम् संस्कृतेन okay that's correct too आम् तदपि सम्यक् Is that the maya संस्कृतेन कथां लिख्यमानः न कथा written alikhat right past tense yeah this is past tense right no but it is I think a better way to write this would be aham katham samskritena likhitwati asam I have written
लिखितवती अस्ति चेत् I wrote इति भवति. अत्र I have written अस्ति चेत् लिखितवती आसम्. Have written because it is have written. It is because it is have written. I mean, technically that should be how it is. सम्यक्. तथापि परीक्षायां वयं अलिखम् अथवा लिखितवान् लिखितवती इति सर्वं अस्तु तर्हि चलति. तत्र सम्यक् भवति चेत् चिन्ता नास्ति. बट् वाट् सन्दीप् महोदय यत् वदति तद् उचितं. Actually, if you want to translate more precisely, then you have to say लिखितवान् अस्मि, लिखितवान् आसम्. अस्तु. सजीव महोदय कृपया वाक्यत्रयं करोतु. Not a full sentence, परन्तु phrases. In that house. तस्मिन् गृहे. उत्तमम्. To these boys. To these two. बालकाय. एताय बालकाय. एतेभ्यः बालकेभ्यः. एताभ्यः बालकाभ्यः. Is it to these boys, right? Not for. Why couldn't you write Why? Right? It can also be Dvitiya. So actually, I think when we look at it, like I'm giving this to those boys. So I'm giving this, giving these for those boys. I think it literally, some kind of, it can be Chaturthi also, is what I thought. चतुर्थी अपि भवितुम् अर्हति. अहम् इदानीं पश्यामि उत्तरे किम् अस्ति इति. परन्तु द्वितीयायां कथं भवति रूपम्? एतान् बालकान्. उत्तमम्. एतान् बालकान्. उत्तमम्. अस्तु. सजीव महोदय कृपया अग्रे. That boy, tam balakam. Tam balakam. Uttamam. Agre. Why is that? Object. Saha balakah. It's not object. Iti likhitamaste. Object. Sorry. Here. No problem. In this sentence, etasmin vakye. Uttamam. To that school. I'll go with the Dvitiya. To that school. Tam vidyalayam. Uttamam. Of these lessons. Etasmai. Shashti, I think. Shashti. Oh, I'm sorry. Shashti. Etasya. Vishayasya. Oh, lessons. Bahuvachanam. Etasya. Eteshu Vishayeshu. Etesham. Oh, I'm sorry. Etesham. Yeah, Etesham Vishayesham. Lesson. Vishayana. Yeah, Vishayana. Yeah. Pathanam. Pathanam. Okay. अस्तु. सजीव महोदय भवान् एव एतदपि करोतु. Of that village, tasya gramasya. Uttamam. This book object. So tam pustakam. Etam pustakam. Right? Yeah. Etam pustakam.
Yes. एतत् पुस्तकम् Etat. Yeah. Object, Yeah. right? Object. Etat. Yeah. Napunsakalinga. Etat etat. नपुंसकलिङ्गं नपुंसकलिङ्गम् Etateva. Etat pustakam. Okay. By these people, etena people janena. Etena janena. Bahuvachana. Oh, I'm sorry. Oh. Etaihi. 1 second, Shada Mahodaya. Etaihi janaihi. एतैः जनैः उत्तमम् These, अन्तिमम् these pens. एताः लेखन्यः. उत्तमम् एताः लेखन्यः उत्तमम् धन्यवादः अत्र भानुमहोदय दयस्य प्रश्नः आसीत् वा आं महोदय in this sentence अस्ति खलु तत्र एतस्मिन् वाक्ये इति सजीव महोदय उक्तवान् अस्मिन् वाक्ये अपि प्रयोगं कर्तुं शक्नुमः खलु आम् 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 एतस्मिन् विषये अहं किञ्चित् वदामि सो वस्तुतः आङ्ग्लभाषायां वयं जानीमः this इत्यस्य रफ्लि समानार्थकौ नास्ति परन्तु संस्कृते पदद्वयम् अस्ति महोदय परिचयपुस्तके अस्ति वा न परिचयः पुस्तके नास्ति तस्मादेव अहं वदामि एतत् सर्वं मनसि स्थापयित्वा परीक्षायां किमपि न लिखन्तु इदं क्षम्यतां किमर्थम् अहं संस्कृते अस्तु एतद् वयं जानीमः इदम् इति अन्यत् शब्दमस्ति अपि च अन्यः शब्दः अस्ति तत् तत् अपि च अदस् शब्दद्वयम् अत्र संस्कृतभारत्यां they usually only teach etat and tat so tasya etat ityasya saptami रूपं भवेत् एतस्मिन् idam ityasya अस्मिन् इति रूपं तथापि तत् तस्मिन् वयं जानीमः अदस् कोऽपि जानाति वा तस्य असौ न असौ नास्ति अमी इति चिन्तयामि किमपि असौ इति प्रथम एकवचनरूपं so this is somewhat more rarely seen I mean if you want examples I can give later parantu etasmin asmin both api both mean this atah द्वयोः उपयोगं कर्तुं शक्नुमः तथापि संस्कृतभारत्याम् एतस्मिन् इत्येव पाठयति अतः एतस्मिन् इत्येव उपयोगं कुर्मः अत्र अमी इति चिन्तयामि किमपि अस्तु तत् अग्रे पश्यामः अस्तु धन्यवादः सजीव महोदय अग्रे कः धन्यवादः महोदय Sandeep Mahodaya. Let all. Oh yes okay मम अवसरः वा शारदा भगिनी शारदा महोदये भवती एव वदतु let all people do work सर्वे जनाः कार्यं कुर्युः उत्तमं बहु सम्यक् कुर्युः अथवा किम्
Other possibility किम्? But all the people do work. सर्वे जनाः कार्यं कृतवन्तः Kurvantu? Let all, right? कुर्वन्तु. कुर्वन्तु कुर्वन्तु लकारः अपि सम्यक्, विधिलिङ्ग् लकारः अपि सम्यक्. कुर्वन्तु. अस्तु. He writes with a beautiful pen. सः writes, लिखति, beautiful pen. सुन्दरीं लेखनीं सः with तृतीया or आम्, तृतीया कथं रूपम्? there is lake. Okay, wait, this name. I should check. What is that? I didn't get it. Lekhanya. लेखन्या. आम्. सुन्दर्याः लेखन्याः. Lekanyah. किमर्थं लेखन्याः? सुन्दर्याः लेखन्याः or सुन्दर्याः लेखन्याः? No, aha. It's just Lekanya. सुन्दर्या लेखन्या. सुन्दर्या लेखन्या सः लिखति. उत्तमम्. अग्रे. There are 100 students in the school. विद्यालये 100 छात्राः सन्ति. In this school इत्युक्ते कथं भवति? विद्यालये or it should be सप्तमी. परन्तु in this school. तस्मिन् विद्यालये 100 छात्राः सन्ति. सम्यक्. How many flowers are in that garden? Garland. Garland. So here also it is Saptami. So Malayam. Was it? सम्यक्. Malayam. In that garland, right? In that garland. No. ಇದಕ್ಕೆ 1 kg ಇದು ಕಲ್ಲು ಉಪ್ಪು ಟಾಟಾ ಸಾಲ್ಟ್ ವಾಣಾಗರ ಕಿಂಗ್ ಸಾಲ್ಟ್ Hindu salt. ಇದು ಕಿಂಗ್ ಸಾಲ್ಟ್. What's that? Malayam. Nam use for Etasyam Malayam. That, right? That garland. एतस्याम् इत्युक्ते this. तस्याम् इत्युक्ते that. तस्यां मालायां कति पुष्पाणि सन्ति? उत्तमम्. अग्रे. In whom are there no false? So तस्मिन् in whom kasyam, isn't it? Kasyaha. I didn't get that. न स्त्रीलिङ्गपदम् अस्ति कस्यां, परन्तु अत्र in whom इति प्रायः पुल्लिङ्गशब्दमेव. Saptami, right? First of all, it's Saptami, isn't it? Saptami. Kasmin. Or it could be Keshu. Keshu. दोषः अस्ति. दोषान् न अस्ति.
दोषाः न सन्ति दोषाः न सन्ति दोषाः न सन्ति प्रथमा विभक्ति दोषाः Can you tell me one sentence? अस्मिन् दोषाः न सन्ति कस्मिन् दोषाः न सन्ति मोहिनी महोदय उक्तवती केषु दोषाः न सन्ति तदपि सम्यक् परन्तु if you are asking in any one person does there exist one person in whom there is no fault ityukte kasmin doshaah na santi But if you use keshu, how will the sentence be? keshu doshaah na santi लोकस्मिन् बहुविधाः जनाः सन्ति लोके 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 सप्तमी और सप्तमी लोके रामशब्दं लोके बहुविधाः जनाः सन्ति in this world तस्मिन् लोके एतस्मिन् लोके एतस्मिन् or asmin, right? Asmin or etasmin. अस्मिन् और एतस्मिन् वयं परीक्षायाम् एतस्मिन् इत्येव लिखामः I have a question. In whom are there no faults? If you use keshu, how will the sentence be? केषु दोषाः न सन्ति in whom keshu I was using keshu because it said whom, not who. That's why I thought, but whom api singular eva I think Keshu is plural, right? it could be plural. Yeah. It could be plural or singular. it could be both ways. Could be both ways. अस्तु सम्यक् धन्यवादः शारदा महोदय इदानीं सन्दीप महोदय कृपया उत्तमानि एतानि चित्राणि भवान् कुत्र कृतवान् where did you buy these very good photographs or pictures where did you buy these very good photographs उन्नतात् वृक्षात् पर्णम् अपतत् leaves fell from tall trees leaves va पर्णम क्षम्यतां leaf fell from tall trees Tree, right? Ekavachanam. Leaf fell from a tall tree. क्षम्यतां, I'm sorry. One leaf. Fell from a tall tree. One leaf. Only one leaf. One leaf. One leaf and one tree. With Vishalayam Nadyam Minaha Santi. In very large rivers, there are fish. Fishes. Minaha Santi. Fishes. river I think plural right? is fish only. Singular. Nadyam is singular. Singular, right? Nadyam is singular. in a river River, so I'm sorry, I'm taking all plural. there Okay. are fish. In very large river, there are, how do you say, fishes or fish? I think fish, right? द्वयमपि Fish. सम्यक् इति चिन्तयामि Yes, there are fish. Okay. एतत् पुस्तकं भवान् पठितवान् वा? Have you read this book? तस्य अक्षराणि सुन्दराणि. His handwriting is very good, very beautiful. His letters are beautiful. letter And it's like handwriting. Yeah. Aksharani is handwriting. Correct only. एतस्यां लतायां सुन्दराणि पुष्पाणि सन्ति. In this creeper there are very good flowers. There are very beautiful flowers. उत्तमं धन्यवादः सन्दीप महोदय अत्र I mean, maybe this was too easy an exercise for Sandeep Mahodaya. Yeah, I know. We should have gotten that. Atra Visheshana Visheshya Balaha. Actually, in all of these 3 slides, Visheshana Visheshya Balaha. So, Etasyam Latayam. Aksharani Sundarani. Sundarani Aksharani. Astu. Tavadev, Idanim, Ekam Kurmaha. Asmakam किम् अस्ति लता
गृहपाठे केचन प्रश्नाः आसन् तेषु प्रश्नद्वयम् इदानीं पश्यामः अस्तु कस्य क्रमः इदानीं वेङ्कटरामन् महोदय सुनीता महोदय सुनीता महोदय कृपया करोतु God may give a boon. Devah varam दद्यात् दद्यात् विशेषरूपमस्ति कुर्यात् दद्यात् शृणुयात् इति जानीयात् तथा सेवः वरं राइट आं वरं वरं sentences were written by me. Maya vakyani Maya vakyani. Why is it ni? Is it just vakyani, right? Vakyani. Okay, I thought you said ni. No, I didn't. Alikanta. कर्मणि प्रयोगः वा अस्तु Were written by me. लिखितानि अस्तु कर्मणि प्रयोगे अलिख्य ख्यन्त किं किम् अवचत् महोदय Alikanta is what I said because it's plural vakyani. सम्यक् अलिख्यन्त Alikhat. I thought it was Alikhan. Isn't it Alikhan? अलिखन् इति कर्तरिरूपं Oh, sorry. लिख्यते अलिख्यन्त इति रूपं तत् सम्यक् सामान्यतया एतेषु सन्दर्भेषु वयं कृदन्तानाम् उपयोगं कुर्मः प्रत्यय कृपया सुनीता महोदय भवती एव वदतु कृदन्त रूपं किं भवेत् Alikhya. No, Alikhya. Wait, Bhavya, please. इक्त प्रत्ययः अस्ति किल क्त प्रत्यय Likhyantam. अलिख्यन्त इति सम्यक् क्रियापदम् उपयुज्य वाक्यनिर्माणं तस्मिन् स्थाने क्त प्रत्ययः आम् मया वाक्यानि लिखितानि लिखितानि उत्तमम् उत्तमं मया वाक्यानि लिखितानि सन्ति अस्तु सन्ति आवश्यकता नास्ति अस्तु अग्रे कृपया Maternal uncle might come to our home. Matulaha asmakam grihe agachet. उत्तमम् उत्तमं मातुलः अस्माकं गृहम् आगच्छेत् Asmakam griham agachet. Let truth be spoken by all. Sarvaihi. So this is karmani prayoga. Sarvaihi satyam uktavyam. वक्तव्यं न वक्तव्यं वक्तव्यम् अथवा वदन्
वदनीयं वदेत् उदितव्यम् आम् वदनीयं सम्यक् सत्यं वदेत् क्षम्यतां वदितव्यम् आम् परन्तु वक्तव्यं वदनीयं संस्कृतभारत्यां तयोः एव रूपाणि दृश्य उपयोगः वक्तव्यम् और वदनीयम् अस्तु two tall trees are in the garden. Dvau tall unnatau vrukshau or vrukshau udyane sta उत्तमम् stah उत्तमम् उत्तमं बहु सम्यक् तत्र द्वौ आवश्यकं वा उन्नतौ वृक्षौ इत्युक्ते द्वौ सूचयति खलु because the word two is there right in the sentence. No, I understand, but dvau, I mean unnat vrukshau can only mean two, right? It's like you don't need when you say chami you don't need Banu Mahadev is very efficient speaker. No. Sentences are like sutras, like they won't have extra, not even one extra letter. Banu Mahodaya midabhashi asti. Midabhashi. I think regardless of which one, right? न महोदयाः अहं केवलं परीक्षाविषये एव पृच्छामि द्वौ आवश्यकं वा न वा भवान् न चिन्तयतु you reach that stage chintayatu Bhavan, I am asking him not to worry. Think about it. I will worry. So wow if we write or don't write it will still be correct. It will be correct, परन्तु परीक्षायां कृपया लिखन्तु द्वौ इति यतः इदानीमेव अपश्यं पुस्तके अस्ति द्वौ It's okay to be more explicit, I guess, right? Right. They might be going with an answer key. Hopefully not. परन्तु वयं न जानीमः. He will not fit into those keys. अस्तु वेङ्कटराम महोदय कृपया अन्तिमं अभ्यासं प्रश्नं करोतु. It's written that other लिखितेषु षष्ठेषु वाक्येषु समानार्थक वाक्यात्र यस्य वाक्यत्रस्य गुणद्वयम् अभिजयनीत. When I asked to clarify and classify two sets of three sentences giving the same meaning, अहं लिखितवान् तेन देवः वन्दितः. यत् कृदन्त कर्मणि प्रयोग एवं पुल्लिङ्ग युक्तव रूप अस्ति. अनन्तरं द्वितीय अवन्तत तेन देवः वन्द्येत. एतदपि कर्मणि लङ् प्रथमम् एकवचनं. किं वदति भवान्? तेन देवः वन्द्येत. एतत् तेन देवः वन्द्येत. तेन वद्यते कर्मणि रूप एव. कर्मणि परन्तु कः लकारः? वन्द्येत लङ् विधिलिङ्ग् रूपेण. अस्तु प्रथमा विभक्ति
एकवचनम् एकवचनम् उत्तमं सः देवं वन्दितवान् वन्दितवान् एव इति न आगच्छति यद् आत्मनेपदे वन्दते यद् एवम् आत्मनेपदम् अस्ति किल आम् वन्दितवान् एकमस्ति वार्ता न अस्ति किल वन्दितवान् परस्मैपदे दृश्यं जायते न आत्मने पदिनः आत्मने पदिनः दातवः तेषामपि इक्तवतु प्रयोगस्य रूपाणि सन्ति एतादृशानि एव रूपाणि वन्दितवान् आरब्धवान् लब्धवान् इति सर्वं ते सर्वे आत्मनि वन्दितव्यं वन्दनीयः सन्ति बट् वन्दितवान् इति आत्मनेपद्यम् अस्ति वा अस्ति अस्ति वयं वदामः किल आरब्धवान् अथवा लब्धवान् वन्दितवान् वन्दितः एवं समान अर्थः किल आम् आम् तेन देव्यः अवन्दत दङ्ग्रूप आत्मनेपद्यं तेन कर्मणि रूपम् ओ अत्र दोषः अस्ति क्षम्यतां दोषः अस्ति किल अत्र रूपं भवेत् किं रूपम् अत्र भवेत् तेन अवन्द्यत क्षम्यताम् अत्र परिशीलनीयं परिष्करणीयम् अवन्द्यत अस्तु अग्रे तेन देवः वन्दितव्यः वन्दितव्यः इति नास्ति वन्दनीयः वन्दितव्यः वन्दनीयः तेन देवः वन्दनीयः वन्दितव्यः समानमेव similar to be, right? कर्मणि प्रयोग सः देवं वन्दतु वन्दतु अस्ति वा नास्ति नास्ति वन्दतां वन्दताम् इति अस्ति क्षम्यतां क्षम्यताम् अत्र बहवः दोषाः सन्ति वन्दतु will be lot lakare वन्दतां क्षम्यतां वन्दतां right yeah सजीव महोदय कृपया परिष्क्रियताम् अत्र अवन्द्यत इति भवेत् अपि च अत्र वन्दताम् इति भवेत् वन्दतां कः लकारः अत्र लोट् लकारः भवेत् वन्दताम् उत्तमम् इदानीं कृपया वदतु के कानि वाक्यानि समानार्थकानि इति अहं लिखितवान् तत्र वन्दितः प्रथम अवन्दत चतुर्थ वन्द्येत वन्द्येत वन्द्ये न परन्तु वन्द्येत इति विधिलिङ्ग् लकारः अस्ति वन्द्येत इति समानार्थम् इति अहं लिखितवान् अस्तु परन्तु तेन देवः वन्दितः तेन देवः अवन्द्यत समानार्थकौ अत्र क्तप्रत्ययस्य रूपमस्ति अत्र लङ् लकारस्य प्रयोगः अस्ति
द्वौ अपि द्वे वाक्ये अपि भूतकालं दर्शयति। अतः समानार्थके तत् सत्यं, परन्तु वन्द्येत इति भूतकालं न दर्शयति किल? न दर्शयति। वन्दितव्यः, देवः वन्दितव्यः। वन्दितवान् अस्ति उक्तवत्, तर्हि वन्दितवान् एव। आम्, अस्तु। अतः तेन देवः वन्दितः, सः देवं वन्दितवान्, अवन्द्यत, तेन देवः अवन्द्यत। एतानि त्रीणि वाक्यानि समानार्थकौ, प्रायः समानार्थकौ। अस्तु। अपि च अन्यत् गणं किम्? अन्यः गणः कः? वन्द्येत, वन्दतां, वन्दतां, वन्द्येत, वन्दनीयः, वन्दनीयः, वन्दितव्यः। आम्, सम्यक् सम्यक्। तेषां कः अर्थः? वन्दनीयः भवे, परन्तु वाक्यत्रयस्य एकः अर्थः अस्ति किल? किं दर्शयन्ति? भूतकाले कर्मणि प्रयोज्यते, न भूतकाले भूतकालमेव न दर्शयति किल? वन्द्येत, वन्दनीयः इति सर्वं भूतकालं कण्डीशनल्। आज्ञा अथवा प्रार्थना, आज्ञा अथवा विधिः, सो डायरेक्शन और ऑर्डर इत्यस्मिन् अर्थे। कृपया प्रश्नः। Let you make the sentence saying let may अथवा should इति अपि। अत्र संभावना नास्ति, not the possibility, विधिः, तस्मादेव विधिः इति लिखितवान्। shall, should, must। अत्रापि सः देवं वन्दतु, वन्दतां, क्षम्यतां, let him worship the deva अथवा he should worship the deva इति सर्वं, तथापि तेन देवः वन्दनीयः, समानार्थकम्। अस्तु। गृहपाठे कोऽपि प्रश्नः आसीत् वा? दोषाः सन्ति। आम् आम् आम्, अहमेव निर्मितवान् एतत् प्रश्नम्। एतं प्रश्नम् अहमेव निर्मितवान्, अतः दोषाः सन्ति, क्षम्यताम्। एव ज्ञातवान् दोषाः सन्ति इति। परन्तु एतत् सर्वम् अहं परीक्षायाः स्वीकृतवान्। I took the rest of the questions. अवशिष्टाः प्रश्नाः परीक्षायाः स्वीकृताः। अस्तु, इदानीं one question. कृपया। The Parichaya book, he writes a translation, don't make a literal translation word by word and give a general meaning. Is it necessary to write the literal translation in the exam, or we give general meaning? General meaning. तथा एव I located the page but I lost it. आम्, अत्र पश्यन्तु, अस्माकं प्रश्नः आसीत्, मोहिनी महोदयायाः प्रश्नः। I have written, अत्र पश्यन्तु, I have written the story in संस्कृतम्। अत्र I have written तत्र कथां संस्कृते लिखितवती इति सम्यक्। तथापि अत्र पश्यन्तु, पुस्तकं दर्शयामि।
अत्र अत्र बाटम् सेण्टेन्स् अस्ति, अन्तिमं वाक्यम् अस्ति, अत्र पठितुं शक्नुवन्ति वा? न महोदय। इदानीमपि भवान् स्क्रीन् शेर् स्टाप् कर्तुं भवान् स्क्रीन् कृपया इदानीं स्पीकर् व्यू वन् सेकेण्ड्। इदानीं दृश्यते वा सर्वान्? अहं कथां संस्कृतेन लिखितवान्। भवान् कृपया वदतु हयवर् महोदय, बिकास् अहं स्पीकर् व्यू। आमाम् इदानीं द्रष्टुं शक्नुवन्ति वा? Can you please can others stop talking? Because when he talks, that only we can see him. Please continue talking, Mode. अहं कथां संस्कृतेन लिखितवती इति अत्र लिखितमस्ति। संस्कृतेन इति अहं कथां संस्कृतेन। अतः this is what they mean by non-literal translation. In Sanskritam इत्युक्ते संस्कृते वयं वदामः, तदपि सम्यक् एव, समानः एव अर्थः, परन्तु संस्कृतभारत्याम् एषा रीति अस्ति, किमर्थम् इति न जानामि, बट् when they say अत्रापि talking in Sanskritam is very easy इति वयं प्रश्नं पूर्वं दृष्टवन्तः। तस्मै अपि संस्कृतेन सम्भाषणं बहु सुलभम् अथवा अतिसुलभम् इति लिखितमस्ति। संस्कृतेन, whenever they say in Sanskritam, you can use संस्कृतेन in the exam. तावदेव। तृतीया विभक्त्याम्। यद्यपि सप्तमी विभक्तेः प्रयोगः अपि सम्यक् एव, अर्थः समानः एव। अस्तु, so I think this is the last I think missing kind of thing that we have not covered in class for the Parichaya exam, but I think the Anuvada paddhatihi bhavantah sarve spashtam jananti kurvanti api tasmin kleshah tavan nasti, atah I think we are all ready to take the exam. Itopi abhyasaha avashyakah tane vayam अग्रिमासु कक्षासु कुर्मः। अस्तु, समयः जातः, अतः कृपया सुनीता महोदय मङ्गलश्लोकं वदतु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ।